ॐ नमो भगवते वासुदेवाय। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। यस्य द्विरदवक्त्राद्या पारिषद्या परशदं विघ्नं निष्टन्ति सततं विश्वक्सेनं तमाश्रये। व्यासं वसिष्ठनप्तारं शक्ते पौत्रमकल्मषं पराशरात्मजं वन्दे शुकतातं तपोनिधिं। व्यासाय विष्णुरूपाय व्यासरूपाय विष्णवे नमो वै ब्रह्मनिधये वासिष्ठाय नमो नमः। अविकाराय शुद्धाय नित्याय परमात्मने सदैकरूपरूपाय विष्णवे सर्वजिष्णवे। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। ॐ नमो विष्णवे प्रभविष्णवे। श्रीवैशम्पायन उवाच। श्रुत्वा धर्मानशेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। श्रीयुधिष्ठिर उवाच। किमेकं दैवतं लोके किं वाप्येकं परायणं सुवन्दकं कमर्चन्दः प्राप्नुयुर्मानवा शुभं। को धर्म सर्वधर्माणां भवतः परमो मदः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। श्रीभीष्म उवाच। जगत्प्रभुं देवदेवमनन्तं पुरुषोत्तमं सुवन्नाम सहस्रेण पुरुषः सततोदितः तमेव चार्चयन्नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्तुवन् नमस्यन् च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं सुवन्नित्यं सर्वदुःखादिको भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्मो दिगतमो मतः। यद्भक्त्या पुण्डरीकाक्षं सवैरर्चेन्द्रः सदा। परमं यो महतेज परमं यो महतभः परमं यो मद्ब्रह्म परमं यः परायणं। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं देवतानां च भूतानां यो व्यपितां। यतः सर्वाणि भूतानि भवन्त्यान्ति युगागमे यस्मिन् च प्रलयं यान्ति पुनरेव युगक्षे। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णु नाम सहस्रं शृणु पापभयपहं। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूदये। ऋषिर्नाम्ना सहस्रस्य वेदव्यासो महामुनिः छन्दोऽनुष्टुप् तथा देवो भगवान् देवकी सुतः। अमृतांशुद्भवो बीजं शक्तिर्देवकीनन्दनः त्रिसामहृदयं तस्य शान्तिर्देवनियुज्यते। विष्णुं जिष्णुं महाविष्णुं प्रभो विष्णु महेश्वरम् अनेकरूपदैत्यान्तं नमामि पुरुषोत्तमम्। अस्य श्री विष्णु दिव्य सहस्रनाम स्तोत्र महामन्त्रस्य श्री वेदव्यासो भगवान् ऋषिः अनुष्टुप् छन्दः श्री महाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतांशुद्भवो भानुरिति बीजं देवकीनन्दन सृष्टिति शक्तिः उद्भव देव इति परमो मन्त्रः। शङ्खभृणदकी चक्रीति कीलकं शाङ्गधन्वा गदाधर इत्यस्त्रं रथाङ्गपाणि रक्षोऽपि इति नेत्रं त्रिसामसामगसामेति कवचं आनन्दं परब्रह्मेति योनिः ऋतुसुदर्शनकाल इति दिग्बन्धक श्री विश्वरूप इति ध्यानं। श्री महाविष्णु प्रीत्यर्थ सहस्रनाम जपे विनियोगः। ध्यानं क्षीरोदनोत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाक्लुप्तास्तनस्तस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्देन पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः भूपादो यस्य नाभ्रिपियतसुलनीलचन्द्रसूर्योच्चनेत्रे कर्णावास शिरोदौर्मुखमविदघ्नो यस्य वासयमब्धिः अन्तस्थं यस्य विश्वं सुरनरगरगोभोगि गन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनभूषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिहृदयानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्सङ्गं कौसुभोद्भासिताङ्गं पुण्योपेदं पुण्डरीकायदाक्षं विष्णुं वन्दे सर्वलोकैकनाथं। नमः समस्तभूतानाम् आदिभूताय भूपृते अनेकरूपरूपाय विष्णवे प्रभो विष्णवे। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुवेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजं। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमद्भुतश्याममायदाक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्गितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रिये। ॐ नमो भगवते वासुदेवाय। ॐ विश्वस्मै नमः। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्यय पुरुष साक्षी क्षेत्रनोक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंह वपु श्रीमान् केशवः पुरुषोत्तमः सर्वसर्व शिवस्थानोर्भूतानि निधिरव्ययः सम्भवो भावनो भर्ता प्रभव प्रभुरीश्वरः स्वयंभू शम्भुरादित्य पुष्कराक्षो महासुनः अनादिनिधनो दाता विदा दातादुरुत्तमः अप्रमेयो ऋषिकेश पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्तष्टस्तविष्टस्तविरोद्रोः अग्राह्य शाश्वत कृष्णो लोकिताक्ष प्रदर्दनः प्रभूतस्तिकगुप्ताम पवित्रं मङ्गलं परम् ईशान प्राणद प्राणो जेष शेष प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतरात्मवान् सुरेश। शरणं शर्म विश्वरेधा प्रजाभवः अह संवत्सरो व्याल प्रत्यय सर्वदर्शनः अज सर्वेश्वर सिद्धा सिद्धि सर्वाधिरच्युतः वृषागपरमेयात्मा सर्वयोग विनुसृतः वसुर्वसुमना सत्य समात्मा संविदः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्र बहुशिरो बभ्रुर्विषयो निषुजिश्रवाः अमृत शाश्वतस्थानुर्वरारोहो महातपाः सर्वगः सर्वविद्वानु विश्वक्सेनो जनार्दनः वेदो वेदविदं व्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्ष सुराध्यक्ष धर्माध्यक्ष कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दंश चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णु जगदादिजः अनगो विजयो जेदा विश्वयोनि पुनर्वसुः उपेन्द्रो वामन प्रांशुरमोघ शुचिरुर्जितः अधीन्द्र संग्रह सर्गो धृतात्मा नियमो यमः वेद्यो वैद्य सदा योगी वीरः माधवो मधुः अधीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महादुदिः अनिर्देश वपु श्रीमान् अमे आत्मा महाधृदत् महेशासो महीभर्ता श्रीनिवास सदाङ्गतिः अनिरुद्ध सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंस सुवर्णो भुजगोत्तमः हिरण्यनाभ सुदभा पद्मनाभ प्रजापतिः अमृत्यु सर्वदृसिंह सन्दादा सन्धिमान् स्थिरः अजो दुर्मर्शन शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरु तमोदाम सत्य सत्य पराक्रमः निमिषो निमिष सृग्वी वाजस्परितुदारधीः अग्रणी ग्रामणि श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृतात्मा संवृत सम्प्रमर्दनः अहः संवर्तको वह्निरनिरोधरणीधरः सुप्रसाद प्रसन्नात्मा विश्वदृक् विश्वभुक् विभुः सत्कर्ता सत्कृत साधु जघ्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्ट शिष्टकृच्युजिः सिद्धार्थ सिद्ध संकल्प सिद्धि सिद्धि साधनः वृषाहि वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानस्य विविक्त सुधिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुको नैकरूपो बृहद्रूप शिपिविष्टप्रकाशनः ओजस्तेजो दुदिधर प्रकाशात्मा प्रतापनः हृदस्पष्टाक्षरो मन्त्र चन्द्रां शुर्भास्कर द्युदिः अमृतांशुद्भवो भानु शशिबिन्दु सुरेश्वरः औषधं जगदस्येतु सत्यधर्म पराक्रमः भूतभव्य भवनाद पवन पावनो नरः कामः कामकृत्कान्त काम कामप्रद प्रभुः युगाधिकृत युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्दजित् इष्टो विशिष्ट शिष्टेशा शिखण्डी नक्षो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रतिद प्राण प्राणदो वासवानुजः अभानिन्द्रधिष्ठान अप्रमित्त प्रतिष्ठितः स्कन्द स्कन्दधरो दुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेव पुरन्दरः अशोकस्तारणस्तार शूरशौर्यजनेश्वरः अनुकूल शदावर्त पद्मी पद्मनिवेक्षणः पद्मनाभो अरविन्दाक्ष पद्मगर्भ शरीरभृत् महर्धिरुद्धो वृद्धात्मा महाशोगरुद्धजः अधुलशरभो भीम समयज्ञो हविर्हरिः सर्वलक्षण लक्षण्यो लक्ष्मीवान् समधिञ्जयः वीक्षरोहितो मार्गो हेतुर्दामोदर सखा महीतरो महाभागो वेगवानं दाशनः उद्भवक्षोभणो देव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थान संस्थान स्थानतो ध्रुवः परर्ति परमस्पष्ट तुष्ट पुष्ट सुभेक्षणः रामो विरमो विरदो मार्गो नेयो नेयो नयः वीरशक्तिमदां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठपुरुष प्राण प्राणद प्रणव पृथुः हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुरदोक्षजः ऋतु सुदर्शन काल परमेष्टि परिग्रहः उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तार स्थावन स्थान प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्वीण सविष्टोभूर्धर्म युवो महामगः नक्षत्रनिमि नक्षत्र क्षम क्षम समीहनः यज्ञैज्यो महेजो क्रतु सत्रं सदाङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञोज्ञानमुत्तमं सुवृत सुमुख सूक्ष्म सुखो सुखद सुहृत् मनोहरो जितक्रोध वीर बाहुर्विदारणः स्वाभिन व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सरो वत्से रत्नगर्भोधनेश्वरः धर्मकुद्धर्मकुद्धर्मी सहस्रमक्षरम् अभिज्ञात सहस्रांशुर्विदाद कृतलक्षणः गभस्तिनेमी सत्त्वस्था सिंहो बुधमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरोगो भद्रगोप्ता ज्ञानगम्य पुरातनः शरीरभूत भृद्भोक्ता कबीन्द्रो भूरिदक्षिणः सोमभोमृत भत्सोम पुरुजित् पुरुषोत्तमः विनयजय सत्यसन्धो दाशाख सत्त्वदां पतिः जीवो विनय दासखि मुकुन्दो मित विक्रमः अम्बोनिन्द्र नुन्दात्मा महोदिशयोन्दकः अजो महार्घ स्वभव्य जिदा मित्र प्रमोदनः आनन्दो नन्दनो सत्यधर्म त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिवृत शान्त्यक्षो महाशृङ्ग कृतान्तकृत् महावराहो गोविन्द सुशेन कनकाङ्गदीं गुह्यो गभीरो गहनो गुप्त चक्रगदाधरः वेदास्वाङ्को जित कृष्णो दृढ सङ्कर्षणच्युतः वरुणो वारुणो वृक्ष पुष्कराक्षो महामनाः भगवान् भगः आनन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णु गतिसत्तमः सुधन्वा खण्ड परशु दारुणो द्रविणपदः दिवश्री सर्वदृग्व्यासो वाजस्परिदयो निजः त्रिसाम साम साम निर्वाणं भेषकं भिषकं सन्न्यासकृष्णम शान्तो निष्ठा शान्ति परायणं शुभाङ्ग शान्ति दशष्ट कुमुद कुवलेशयः गोखितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ति निवृतात्मा संशय क्षेम कृच्छिवः श्रीवत्सवक्षा श्रीवासा श्रीपति श्रीमदामरः श्रीधर श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमा लोकत्रयाश्रयः। स्वच्छ सदानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कृतिचिन्न संशयः उदीर्ण सर्वदक्ष शूर नीश शाश्वत स्थिरः भूषयो भूषणो बुद्धिर्विशोगशोकनाशनः अर्चिष्मान् अर्चित कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथ प्रत्यक् औमिद विक्रमः कालनेमिनिः वीर शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशका हरिः कामदेव कामबाल कामिकान्तकृता कामः अनिर्देश वभु विष्णु वीरो नन्दोदनञ्जयः ब्रह्मण्यो ब्रह्मकृ ब्रह्म ब्रह्म ब्रह्मवर्धनः ब्रह्म विद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेजो महोरगः महाक्रतुर्महायज्वा महायज्ञो महाकविः सव्यसभ प्रियस्तोत्रं सुधिस्तोदोरणप्रियः पूर्णपुरे पुण्य पुण्यकीर्तिन्द्रामयः मनोजवस्तीर्थकरो वसुहृदा वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सकृति सदा सद्बुद्धि सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवास सुयामुनः भूतावासो वासुदेव सर्वसुनिलयोन्दरः दर्पः दर्पदुद्धृतो दुर्धरोधपराजितः विश्वमूर्तिर्महामूर्तिर्धीतमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्ति शताननः एकोनैक सवकाकिकें यत्तत्पदमनुत्तमं लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गचङ्गजाङ्गदी वीरकाभिषमचन्य कृता चिलचुलञ्जलः अमानीमान दोमान्यो लोकस्वामी लोकधृत् सुमेधामेध जोधन्य सत्यमेधा धराधरः तेजो वृक्षो दुधिधर सर्वसत्सम्प्रदाम्बरः प्रग्रहो निग्रहो व्यङ्गो नैक शृङ्गो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भाव चतुर्वेद विधेदपात् समावर्तो निवृतात्मा दुर्जयो दुर्धिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावसु दुरारिकां शुभाङ्गो लोक सारङ्ग सुदन्तु सन्तुवर्तनकः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भव सुन्दर सुन्दर रत्ननाभसुलोचनः अर्कोवाच सनशृङ्ग जयन्त सर्वविजयी सुवर्णबिन्दु रक्षोभ सर्ववागीश्वरेश्वरः महाह्रदो महाकर्तो महाभूतो महानिधिः कुमुद कुन्दर कुन्द पर्जन्य पावनो निलः अमृताशुमृतवपु सर्वज्ञ सर्वतोमुखः सुलभ सुहृद सिद्ध शत्रुजि चतुर्तापनः नैग्रोदोदुम्बर चाणूनान्ध्रनिषूदनः सहस्राक्षि सप्तजिह्व सप्तैद सप्तवाहनः अमूर्तरण गोचन्त्यो भयकृद्भयनाशनः अनुर्बृह कृशस्थूलो गुणभिन्निर्गुणो महान् अधृतस्वधृतस्वस्य प्राग्वंशो वंशवर्धनः भारभृत्कदिदो योगी योगीश सर्वकामदः आश्रमश्रमण क्षाम सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमिदादमः अपराजित सर्वसहोद नियमो यमः सत्त्ववान् सात्विक सत्य सत्य धर्मपरायणः अभिप्राय प्रियार्कोर्क प्रियकृत् प्रीतिवर्धनः विकासकदेशोधि सूर्यजित् बुभुः रविर्विरोचन सूर्य सविता रविरोचनः अनदोहुत बुद्भोक्ता सुगतो नैकजोग्रजः अनिर्विण सदामर्षि लोकाधिष्ठानमद्भुतः सना सना तनदम कपिल कबिरपेह स्वस्ति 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 बुद्ध स्वस्ति दक्षिणः अरौद्र कुण्डली चक्री विक्रम उचित शासनः शब्दाधिका शब्दसखा शिशिर शर्वरीकरः अक्रूरपे श्रोदक्षो दक्षिण क्षमणाम्बरः विद्वतम वीतभय पुण्यश्रवण कीर्तनः उत्तारणो दुष्कृतिका पुण्य स्वप्ननाशनः वीरकारक्षण सन्दो जीवन पर्यवस्थितः अनन्तरूपो अनन्त श्रीजितपन्युर्भयापकः चतुरश्रो कबीरात्मा विदिशो व्यादिशो दिशः अनादिर्भुर्भुवो लक्ष्मी सुविरारुजराङ्गतः जनो जन जन्मादिर्भीमो भीम पराक्रमः आधारन्दलि योदादा पुष्पः स प्रजाग्रह ऊर्ध्वग सप्तदाचार प्राणद प्रणवपणः प्रमाणं प्राणनिरय प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविधिकर्म जन्म मृत्युजराधिकः भुर्भुवस सरस्तार सविधा प्रपितामहः यज्ञोज्ञ परितज्ञ यज्ञाङ्गो यज्ञवाहनः यज्ञ पृथक् कृतज्ञ यज्ञ यज्ञ साधनः यज्ञान्तकृत ह्यगुह्य अन्न अन्नाद एव च आत्मयोनि स्वयं जातो वैकान समगायनः देवकी नन्दन षष्ठ सिद्धीश पापनाशनः शङ्खबृन्नन्दगी चक्री शाङ्गधन्वगदाधरः रथाङ्गपाणि रक्षोभ्य सर्वप्रहृणादः सर्वप्रहृणाद ओं नमः इति वनमाली गदी शङ्गी शङ्गी चक्रचनन्दगी श्रीमन्नारायण विष्णु वासुदेव परीक्षितु वनमाली गदी शङ्गी शङ्गी चक्रचनन्दगी श्रीमन्नारायण विष्णु वासुदेव परीक्षितु वनमाली गदी शङ्गी शङ्गी चक्रचनन्दगी श्रीमन्नारायण विष्णु वासुदेव परीक्षितु श्रीवासुदेव परीक्षितु ओं नमः इति संकीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्यनामशेषण प्रकीर्तितं य इदं शृणुयान् नित्यमिच्छाभि परिकीर्तयेत् न शिवं प्राप्नुयात् किञ्चित् स्वमूत्रे हजमानवः वेदान्तगो ब्राह्मणस्य द्रव्यो विजयी भवेत् वैशोधन समृद्धस्य शास्त्रया सुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाः भक्तिमान्य सदोताय शुचिगद्गदमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् एष प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रेय प्राप्नोति श्रेय प्राप्नोतनुत्तमं न भयं क्वचिदाप्नोति वीरं तेजश्च विन्दति भवति रोगो द्युतिमान् बलरूपगुणान्वितः रोगार्थो मुच्यते रोगात् बन्धो मुच्येत बन्धनात् भयन् मुच्येत भीतस्सु मुच्येत अबन आपतः दुर्गान्नतिरत्याशु पुरुष पुरुषोत्तमं शिवनाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेव श्रीयोमर्त्य वासुदेव परायणः सर्वपाप विशुद्ध याति ब्रह्म सनातनं न वासुदेव भक्तानाम शुद्धं विद्यते क्वचित् जन्म मृत्युं जराव्याधि भयं नैवोपजायते इमं सर्वमदीयान श्रुता भक्तिसमन्वितः युज्येतात्मसुखशान्ति श्रीधर स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्य न लोभो न शुभामतिः भवन्ति कृत पुण्यानां भक्तानां पुरुषोत्तमे देवस्य चन्द्रार्क नक्षत्रकं दिशो दुर्महोदधिः वासुदेवस्य वीरेण विधृतानि महात्मनः ससरासुर गन्धर्वं चायक्षौरकराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धि सत्त्वं तेजोबलं धृतिः वासुदेवात्मनज्ञाः क्षेत्रं क्षेत्रेण एव च। सर्वगमनमाचार प्रथमं परिकल्पते। आचार प्रभो धर्मो धर्मस्य प्रभुरच्युतः ऋष्यपीतरो देव महाभूतानि धातवः जंगमाजंगमं चेदं जगन्नारायणोद्भवं योगज्ञानं तथा साङ्ख्यं विद्याशिल्पादिकर्मज वेदशास्त्राणि विज्ञानमेतत्सर्वं जनार्दनात् एको विष्णु महद्भूतं पृथग्भूतान्यनेकशः त्रिलोक्यां व्यापभूतात्मा भुक्ते विश्वभुगव्ययः इमं सर्वं भगवतो विष्णुव्यासेन कीर्तितं फडेते इच पुरुषश्रेय प्राप्नु सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुमव्ययं भजन्ति ये पुष्कराक्ष नदयान्ति पराभवं नदयान्ति पराभव। ओं नमः इति। श्री अर्जुन उवाच। पद्मपत्र विशालाक्ष पद्मनाभसरोत्तम भक्तानामनुवृत्तानां त्राता भवजनार्दन। श्री भगवानुवाच। यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन सुदेव न संशयः सुदेव न संशयो। नमः इति। श्री व्यासोवाच। वासनादासुदेवस्य वासिदं भुवनत्रयं सर्वभूत निवासोऽसि वासुदेव नमोऽस्तुते श्रीवासुदेव नमोऽस्तुते। ओं नमः इति। श्री पार्वतीवाच। केनोपायेन लघुना विष्णु नाम सहस्रकं पठितर्पण्डित नित्यं सोढुमिच्छाम्यहं प्रभो। श्री ईश्वरोवाच। श्रीराम राम रामेति रमे रमे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रमे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रमे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम नाम वरानन। ओं नमः इति। श्री ब्रह्मवाच। नमो सनन्दाय सहस्रमूर्ते सहस्रपादाक्षिरुर्वाकवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटिगुधाम्ने नमः सहस्रकोटिगुधाम्ने नमो। ओं नमः इति। श्री सञ्जय उवाच। यत्र योगेश्वर कृष्णो यत्र पार्थो धनुर्धरः तत्र श्री विजयो बुद्धिर्ध्रुवा निधिर्मधुर्मम। श्री भगवानुवाच। अनन्या चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहं परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे। आर्ताविशनाशितलातभीता घोरेषु च व्याधिषु वर्तमानाः सत्कृत्य नारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्तु। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। ॐ नमो भगवते वासुदेवाय। Thank you.